5కో 8కో ఒకటి ఉన్నాయి గురుగారు. బిల్వాలు తీసుకొచ్చాను కదా. हरि ओम जय गुरुभ्यो नमः. हरि ओम ओम आगमार्थं देवानां गमनार्थं रक्षतां गुरुघण्टां तत्त्वदेवताह्वानलाञ्छनम्. ओम देवीं वागमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमो यन्दुहानादेनुर्वागस्मानुवसुष्वदयितो अयं मुहूर्तः सुमुहूर्तोऽस्तु. यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संस्मरणात्मं सां सर्वतो जयमङ्गलं. तदेव लग्नं सुदुनन्तदेवताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीवदेवें ह्रियकुं स्मरामि. यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विरजोर्भोदरध्रुवानि धर्मधर्मा स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं प्रजामि शरणं हरिं. सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम्. तेषां हृदिस्थो भगवान् मङ्गलायतनं हरिः. लाभस्तेषां जयस्तेषां गुरस्तेषां पराभवः. येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः. आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्. सुमुखश्चैकविन्दश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्धपूर्वजः षोडशैतारनामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्त्रासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः. सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवि नारायणे नमोऽस्तुते. श्रीलक्ष्मीनारायणाभ्यां नमः. उमामहेश्वराभ्यां नमः. वाणीहिरण्यगर्भाभ्यां नमः. श्रीपुरन्दराभ्यां नमः. अरुन्धदेवहिष्ठाभ्यां नमः. श्रीसीतारामाभ्यां नमः. सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः. मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव. नारायणं पद्मभवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यं श्रीशङ्कराचार्यमथास्य पद्मा पादं च हस्तामलकं च शिष्यं तन्त्रोटकं वार्थिककारमन्यम् अस्मद्गुरुं सन्ततमानतोऽस्मि. श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करम्. सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्. आगम्य ॐ केशवाय स्वाहा. ओम गोविंदाय नमः. विष्णवे नमः. मधुसूदनाय नमः. त्रिविक्रमाय नमः. वामनाय नमः. श्रीधराय नमः. ओम ऋषिकेशाय नमः. पद्मनाभाय नमः. दामोदराय नमः. संकर्षणाय नमः. वासुदेवाय नमः. ओम प्रद्युम्नाय नमः. अनिरुद्धाय नमः. पुरुषोत्तमाय नमः. मधोक्षजाय नमः. नारसिंहाय नमः. अच्युताय नमः. जनार्दनाय नमः. ओम उपेन्द्राय नमः. ओम हरये नमः. श्रीकृष्णाय नमः. उत्कृष्टभरविषादाः ये ते भूमिभारकाः येतेषामगदोधेन ब्रह्मकर्मसमारभे प्राणायामे विनियोगः. शुभाभिषदयार्थं च शुभे शोभने मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य वायव्योत्तरदेशे कृष्णागोदावरीयोर्मध्यदेशे श्री उमामहेश्वरस्वामिदेवालये समस्तदेवता ब्राह्मण हरिहरसन्निधौ ब्रह्मणः द्वितीयपदार्थे श्वेतपराः कल्पे वैवस्वतमन्त्रे कलियुगे प्रथमपादे अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन स्वस्ति श्रीशार्वर्णाम संवत्सरे दक्षिणादिने शरदृतो निजाश्वयुजमासे शुक्लपक्षे त्रयोदशी युक्त चतुर्दश्याम्
गुरुवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं विशेषणविशिष्टायां शुभऋतौ अस्मिन् देशे स्थितानां ब्राह्मणानां सर्ववर्णानां सर्वेषां भक्तजनानां च सर्वोपद्रवशान्त्यर्थं राजराष्ट्रग्राम यजमानर्चकाचार्य साचकपरिचारकाभिवृद्ध्यर्थं नानागोत्राणां नानायजमानानां क्षेमस्थैर्यधैर्यविजयायुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विधा फलपुरुषार्थसिद्ध्यर्थं लोककल्याणसिद्ध्यर्थं पवन महर्षि गोत्रोद्भवस्या गुट्टुमुक्कल वीरशली नामधेयस्या धर्मपत्न्या विजयलक्ष्मी नामधेयायाः समुद्रस्या विनील नामधेयस्या समुद्रिकस्या उत्तराभाद्रनक्षत्रे मीनराशौ जातायाः विनम्रा नामधेयायाः सकुटुम्बस्या क्षेमस्थैर्यधैर्यविजयभयायुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधा फलपुरुषार्थसिद्ध्यर्थं श्रुतिस्मृतिपुराणोक्तफलसिद्ध्यर्थं भक्तिज्ञानवैराग्यसिद्ध्यर्थं श्री उमामहेश्वरस्वामिदेवता अनुग्रहप्रसादसिद्ध्यर्थं श्री उमामहेश्वरस्वामिदेवता अनुग्रहप्रसादसिद्धिद्वारा यजमानस्य कुमार्याः शीघ्रमेव उन्नत उद्योगप्राप्तिपूर्वका शीघ्रमेव पाणिग्रहणाधिकारसिद्ध्यर्थं विवाहाधिकारसिद्ध्यर्थं यथाशक्ति लघुन्यासपूर्वकरुद्रवाराभिषेचनं च करिष्ये तरङ्ग कलशाराधनं करिष्ये कलशं गन्धपुष्पाक्षरैरभ्यर्च्या कलहस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले रुद्रस्थितो ब्रह्मा मध्ये मातृगणास्थिताः कुक्षोर्सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो यथर्वणः अङ्गैश्वरैताः सर्वे कलशाम्बुसमाश्रिताः ॐ आकलशे शुभावति पवित्रे परिहस्यते उक्थैर्यज्ञेषु वर्धते आपो वायुकं सर्वं विश्वाभूतानि यावः प्राणावानावः प्रजवावो नमावो मृतमावस्समराणावो विराडावस्वराडावश्चन्दागस्यावो ज्योतिगस्यावो यजोगस्यावः सत्यमावः सर्वा देवता आपो भूर्भुवस्वरावो गङ्गे यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी योजनेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा कृष्णवेणी गौतमी भागीरथी च विख्याताः पञ्चगङ्गावगीतराः आयान्तु श्री उमामहेश्वर स्वामदेवता अभिषेचनार्थं यजमानस्यानुदक्षेकारकाः कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य दीपं सम्प्रोक्ष्य आत्मानन्द सम्प्रोक्ष्य अपवित्रः पवित्रो वा सर्वावस्थाङ्गतो विवा यस्मरेत् पुण्डरीकाक्षं समाख्याभ्यन्तरशुचिः आदौ निर्विघ्नेन तत्समाप्त्यर्थं श्रीमहागणाधिपति प्रार्थनं करिष्ये ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिस्तेरसादनं सयुज्यनेन सविशा सजन्मना सपुत्रैर्वाजं भरतेधनाण्डुभिः देवानां यः पितरमाविवासरश्रद्धामना हविषा ब्रह्मणस्पतिं श्रीमहागणाधिपतये नमः प्रार्थननमस्कारां समर्पयामि शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे श्री श्री महागणाधिपतये नमः। श्री महागणाधिपतये नमः। ध्यायामि। ओम अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत्। शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं दशभुजकं सर्वाभरणभूषितं नीलग्रीवकं श्रीधाङ्गजह्नं नागं यज्ञोपवीतिनं नागाभरणभूषितं व्याघ्रचर्मोत्तरीकं कमण्डलवक्षसूत्र धरमभयवरकरकं शूलहस्तं कलन्तं कपिलजटिकं शिखामुद्योजधारणं वृषस्कन्धसमारूढ उमा देहार्धधारणम् अमृतेनामृतं हृष्टं दिव्यभोगसमन्वितं
दिग्देवता समायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् अथात्र देवता स्थापयेत् प्रजनने ब्रह्मादिष्ठतो पादयोर्विष्णुस्तिष्ठतो हस्तयोर्हरस्तिष्ठतो बाह्वोरेन्द्रस्तिष्ठतो जठरे अग्निस्तिष्ठतो हृदये शिरस्तिष्ठतो कण्ठे वसवस्तिष्ठन्तो वक्त्रे सरस्वती तिष्ठतो नासिकयोर्वायुस्तिष्ठतो नयनयोश्चन्द्रादित्योतिष्ठेतां कर्णयोरश्नोतिष्ठेतां ललाटे रुद्रास्तिष्ठन्तो मूर्ध्न्यादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायां वामदेवस्तिष्ठतो पृष्ठे विनायके तिष्ठतो हृदशूले तिष्ठतो पार्श्वयोश्वाचन्द्रो तिष्ठेतां सर्वतो वायुस्तिष्ठतो तदोऽग्निज्वालामालाः प्रयुतास्तिष्ठन्तो सर्वेष्वङ्गे सर्वा देवता यथास्थानं तिष्ठन्तो मां रक्षन्तु मम यजमानकं रक्षन्तु ॐ अग्निर्वे वाचिष्ठितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्वे प्राणेषितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषिष्ठितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनोहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे स्थिताः श्रोत्रकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी आपो मे रेतसि स्थिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे स्थिता शरीरकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि कोशधिवनस्पतयो मे लोमसश्चिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले स्थितः बलगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि स्थितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यो स्थितः मन्यहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मान आत्मनि स्थितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागारो पुनः प्राणः पुनरागोरमागारो वैश्वानरो रश्मिभिर्वाधानः अन्तस्तिष्ठत्वमुदस्य गोपाः एवं यथा लिङ्गमङ्गानमृत्य देवम् आत्माञ्जमृत्याराधयेत् आराधितो मनुष्येस्त्वं शुद्धेर्देवासुरादिभिः आराध्यां भक्त्या त्वां मां गृहाण महीश्वरः स्वामिन् सर्वजगन्नाथयावत् पूजांसाकं तावत्त्वं प्रीतिभावेन लिङ्गेऽस्मिन् सन्निधिं कुरु आवाहितो भव स्थापितो भव सन्निहितो भव सुरुद्धो भव कुण्डितो भव प्रसीद प्रसीद ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिवबन्धनान् मृत्योर्मुक्षे यमामृतानादो श्रीउमामहेश्वरस्वामिने नमः ध्यायामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिवबन्धनान् मृत्योर्मुक्षे यमामृतानादो रत्नसिंहासनं समर्पयामि सद्यो जातं प्रवत्यां सद्यो जाताय वै नमो नमः पादयोः पाद्यं समर्पयामि भवे भवेनाथ भवे भवस्वां हस्तयोः अर्घ्यं समर्पयामि भवोद्भवाय नमः मुखे आचमनीयं समर्पयामि वामदेवाय नमः स्नानं शम्भवे नमः ॐ नमः शम्भवे नमः योभवे नमः शङ्कराय नमः यस्कराय नमः शिवाय च शिवतराय च वामदेवाय नमः स्नानं समर्पयामि श्री उमामहेश्वरस्वामिने नमः वामदेवाय नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि रुद्राय नमः भस्मविलेपनं समर्पयामि रुद्राय नमः भस्मविलेपनं समर्पयामि कालाय नमः गन्धं समर्पयामि कालाय नमः गन्धं समर्पयामि कलविकरणाय नमः अक्षतान् समर्पयामि बलविकरणाय नमः बिल्वदलानि समर्पयामि बिल्वदलानि समर्पयामि श्री उमामहेश्वरस्वामिने नमः बलविकरणाय नमः पुष्पं समर्पयामि बलाय नमः श्री उमामहेश्वरस्वामिने नमः धूमाघ्रापयामि बलप्रबोधनाय नमः श्री उमामहेश्वरस्वामिने नमः दीपं दर्शयामि सर्वभूत दमनाय नमः नैवेद्यम् गायत्र्यार्धे प्रोक्ष्य मध्ये मध्ये पानीयं समर्पयामि शुद्ध आचमनीयं समर्पयामि मनोन्मनाय नमः ताम्बूलार्थे अक्षतान् समर्पयामि मङ्गलनीराजनम्
ॐ अघोरेभ्यो रघोरेभ्यो घोरघोरदरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः श्री उमामहेश्वरस्वामिने नमः कर्पूरनीराजनमर्पयामि नीराजनानन्तरम् आचमनीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो श्री उमामहेश्वरस्वामिने नमः सुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिणनमस्कारान् समर्पयामि भवं देवं तर्पयामि शर्वं देवं तर्पयामि ईशानं देवं तर्पयामि पशुपतिं देवं तर्पयामि रुद्रं देवं तर्पयामि उग्रं देवं तर्पयामि भीमं देवं तर्पयामि महान्तं देवं तर्पयामि भवस्य देवस्य वक्त्यं तर्पयामि शर्वस्य देवस्य वक्त्यं तर्पयामि ईशानस्य देवस्य वक्त्यं तर्पयामि पशुपतेर्देवस्य वक्त्यं तर्पयामि रुद्रस्य देवस्य वक्त्यं तर्पयामि उग्रस्य देवस्य वक्त्यं तर्पयामि भीमस्य देवस्य वक्त्यं तर्पयामि महातो देवस्य वक्त्यं तर्पयामि ॐ घोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो श्री उमामहेश्वरस्वामिने नमः नमस्कारान् समर्पयामि ॐ आशास्ते यज्ञयजमानोऽसौ आयुराशास्ते सुप्रजास्तमाशास्ते प्रजापवनस्यामाशास्ते उत्तरान् देवयस्यामाशास्ते भूयो हविष्करणमाशास्ते दिव्यं धामाशास्ते विश्वं प्रियमाशास्ते यजनेन हविषाशास्ते तदस्यातदोऽध्यारो तदस्मै देवानानन्दां तदग्निर्देवो देवेभ्यो वदते अयमग्नेर्वानुषाः इष्टं च वीरं च वेजनोऽद्यावा पृथिवी अगंहरस्वाराम् एकतिर्वामस्येदं च नमो देवेभ्यः उत्तरदश्चण्डीश्वराय नमः शिवनिर्माय विषस्य ह्रां नमः शिवाय ह्रीं नमः शिवायै अथ पञ्चामृतस्नानम् ॐ आज्ञायस्व सवेदे विश्वतः सोमवृष्णयम् भवावाजस्य सङ्गते श्री उमामहेश्वरस्वामिने नमः क्षीरेण स्नपयामि ॐ दधिक्रामन्नोकारुषं जिष्णोरश्वस्य वालिनः सुरभिनो मुखाकरत्रण आयुगुंशितारिषदो श्री उमामहेश्वरस्वामिने नमः दध्ना स्नपयामि ॐ शुक्रमसद्योजनसतेजोष देवो वस्तविनोत्मनात्मच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः श्री उमामहेश्वरस्वामिने नमः आद्येन स्नपयामि ॐ मधुवातारतायते मधुक्षरं सिन्धवः माद्रीयेन सन्तोषभिः मधुरक्तमुदोषधि मधुमत्पार्थिवकुं रजः मधुद्यौरस्तु नः पिता मधुमान्दो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माद्वीर्गावो भवन्तु नः श्री उमामहेश्वरस्वामिने नमः मधुना स्नपयामि ॐ स्वादुः पवस्वदिव्याजन्मने स्वादुरिन्द्राय सुहवेदुनाम्ने स्वादुर्मित्राय वरुणाय वायने बृहस्पतये मधुभागुम् अलाभ्यः श्री उमामहेश्वरस्वामिने नमः शर्करया स्नपयामि ॐ या फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगं हसः मासिमाचपृष्ठान्यवयन्ति मासिमास्य निग्राह्या गृह्यन्ते मासिमास्येव वीर्यं ददति मासां प्रतिष्ठित्या
उपरिष्ठान् मासां पृष्ठानि वयं जलस्मादुपरिष्ठादोषधय फलं गृह्णन्ति। श्री उमामहेश्वरस्वामिने नमः। फलोदकेन स्नपयामि गन्धोदकम्। ॐ गन्धद्वारान्तराधर्षानित्यपुष्टाङ्गरीशनीम् ईश्वरीगुं सर्वभूतानां तामिहो वह्मये श्रियं। श्री विरूपा श्री उमामहेश्वरस्वामिने नमः। श्री उमामहेश्वरस्वामिने नमः। गन्धोदकेन स्नपयामि। ॐ भस्मोदकम्। ॐ मानस्तोके जनये मान आयुषिमानो गोषुमानो अश्वेश्वरीदिशः वीरान् मानो रुद्रपालितो दधीर्हविष्मन्तो नमसा विधेमते। प्रियायुषं जमलग्ने कश्यपस्य प्रियायुषं यद्देवानां प्रियायुषं तन्मे अस्तु प्रियायुषं। श्री उमामहेश्वरस्वामिने नमः। भस्मोदकेन स्नपयामि बिल्वोदकम्। ॐ मानो महान्तमतमानो अर्भकं मानमुक्षन्तमतमानमुक्षितं मानो वधे प्रियं मोदमातरं प्रियामानस्तनवो रुद्ररीशः। श्री उमामहेश्वरस्वामिने नमः। बिल्वोदकेन स्नपयामि पुष्पोदकम्। ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति पुष्पावदे प्रसोवदे फलिनील फला उदा अश्वायुर्वेदपारयिष्णवः। श्री उमामहेश्वरस्वामिने नमः। पुष्पोदकेन स्नपयामि रुद्राक्षतोदकम्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनात् मृत्योर्मुक्षेमामृतादो। श्री उमामहेश्वरस्वामिने नमः। रुद्राक्षतोदकेन स्नपयामि। ॐ अथमलापकर्षस्नानम्। ॐ आपोहिष्ठामयोगवस्थानपूर्तेन दादना महेरणाय चक्षसे योगशिवनमोरहस्तस्य पालयदेहनः उषतीरिव मातरः तस्मारङ्गमामगो यस्य क्षयाय जिन्वथा आपो जनयथा जनः। श्री उमामहेश्वरस्वामिने नमः। बलापकर्षस्नानं समर्पयामि। हिरण्यवर्णाहृदयपावकायासुजातः कश्यपो यास्मिन्द्रः अग्नीयागर्भं ददरे विरूपास्ताः आवश्यकस्यो नाभवन्तो यासाधूम्राजावरणो याजमध्ये सत्यान् हृदे अभवश्चिञ्जनानां मधुश्चतुश्चतयो याः पावकास्ताः आवश्यकस्यो नाभवन्तो यासां देवादिगृह्णन्ति भक्षणीयान्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्दन्तशिप्रास्ताः आवश्यकस्यो नाभवन्तो शिवेन मा चक्षुषावश्यदावशिवया धनुः वस्त्रसर्वजं मे सर्वागम् अग्नेगं रक्तसरो हवे भोमयवत्सो बलमोढो निधत्ताः। श्री उमामहेश्वरस्वामिने नमः। मलापकर्षस्नानं समर्पयामि। ॐ अस्य श्रीरुद्राध्याय कृष्णमहामन्त्रस्य अघोर ऋषिः अनुष्ठुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसाभावित्यः परमपुरुषः स एष देवरुद्रो देवता अग्निकृतमायुष्टकायागुम् एकरुद्राभिषेचने विनियोगः एका गायत्री छन्दः तिस्रोऽनुष्टुभः तिस्रः पङ्कजः सप्तानुष्टुभः देजगत्यौ परमेष्ठी ऋषिः श्री साम्ब सदाशिवप्रसादत्यर्थे यते विनियोगः। ॐ अग्निहोत्राग्ने पुष्टाभ्यां नमः। ॐ दशवर्णमासाग्ने दशरेभ्यां नमः। ॐ चातुर्मास्याग्ने मध्यमाभ्यां नमः। ॐ निरूढवशमन्धात्मने अनामिकाभ्यां नमः। ॐ ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः। ॐ सदरकृतात्मने कर्दलकपुष्टाभ्यां नमः। ॐ अग्निहोत्रात्मने हृदयाय नमः। ॐ दशवर्णमासाग्ने दशरे स्वाहा। ॐ चातुर्मास्याग्ने शिखायै पशुडु। ॐ निरूढवशमन्धात्मने कवचायुम्। ॐ ज्योतिष्ठोमात्मने त्वत्पदाय भौषडु। ॐ सदरकृतात्मने त्लाय वडु। भूर्भुवस्वरोमदिरि बन्धाध्यानम् आपादानभस्तरान्तवगनब्रह्माणवामिस्त्रभ्योतिस्पाणिकलिङ्गमूलविरधत्पूर्णेन्द्रान्तामृतैः हस्तोगातमेकमीशवर्षमुद्रानवाकाञ्चपन् ध्याये दीप्सितसिद्धये द्रववरं विद्रोवेक्षिवम् ब्रह्माण्डव्याप्तदेहा भसतिमुद्रा भासमाना भुजङ्गैः कण्ठे कालाक्षवर्ता कलदिशिखराश्चण्डकोदण्डहस्ताः
रक्ष्या रुद्राक्षमाना सुरजमभशाम्भवामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तः प्रकटितविभवानः प्रयच्छन्ति सौख्यं शञ्चमे वजष्टमे प्रजञ्चमे रुकामष्टमे कामष्टमे सौमनहष्टमे भद्रञ्चमे श्रेयष्टमे वस्यष्टमे षष्टमे भगष्टमे त्रिगणञ्चमे हितात्मे दत्तात्मे क्षेमष्टमे द्विदष्टमे विष्णञ्चमे महष्टमे धुम्मिच्चमे ज्ञापञ्चमे सोष्टमे प्रदोष्टमे शीरञ्चमे नयष्टमपदञ्चमे अमृञ्चमे यक्ष्मञ्चमे रामञ्चमे जीवादष्टमे दीर्घायुक्तञ्चमे मित्रञ्चमे भजञ्चमे सुगञ्चमे वीरञ्चमे सोषाटमे सुरञ्चमे श्री उमामहेश्वर स्वामी नमः ध्यायामि सद्यो जातं प्रवद्याद्यो जाताय वै नमो नमः पादयोः पाद्यं समर्पयामि भवे भवेनाथ भवे भवस्मां हस्तयोः अर्घ्यं समर्पयामि भवोद्भवाय नमः मुखे आचमनीयं समर्पयामि वामदेवाय नमः स्नानं शम्भवे नमः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतो दैशते नमः नमस्ते अस्तु धन्वने बाहुभ्यां तदे नमः याते शिवतमाशिवं भगवदेशनो शिवाजपत्यायातपदजानो रुद्रमणया याते रुद्रशिवाजनो रघोरापावकाशिनी अयानस्तनुवाचन्तमया गिरिजन्ताभिजाकशीः यामिषं गिरिजन्तहस्ते विघर्ष्यस्तवे शिराङ्गिरिध्वजां कर्वाणि वंशे पुरुषं जगतो शिरे नवजसात्मा गिरिशाक्षामदामसि विधानः सर्वविद्यगरयक्ष्मगुं सुमना असतो अध्यको चतुर्विभक्ता प्रथमो दैव्योऽभिषको अहेकश्च सर्वाञ्जम्भयन् सर्वानाश्चजार्धान्यः असो यस्ताम्रो अरुणभूतवभ्रुष्टमण्डलः ये क्षेमागं रुद्राभिगो यक्षश्चिरासहस्रशो वै शामुञ्जेड धीमहि असो यो सर्पजनीलग्रीवो विलोहितः उदैनं गोपान्तखण्डकचन्द्रहार्यः उदैनं विश्वाभूतानि दृष्टोमृतजानः नमो अस्तुनीलग्रीवाय सहस्राक्षाय वीषुषेः अथो ये अस्ति सत्त्वारोहं तेभ्यो नमः प्रमञ्चलन्नस्तु योरात्मयोध्यां याष्टदेहस्य युवः पराता भगवो भवा अवलभ्यजरुद्रगुं सहस्राक्षशुरे विशेषविद्यानामुख शिवो नः सुमना भव विद्यन्धरपदर्दिनौषं योगानमागं उदा अनेकन्नस्येषव आभरस्य शङ्कतिः याते सर्वेषुष्टमहस्ते बभोपदेशनो तयास्मान् विश्वरस्तव यक्ष्मया परिभुजा नमस्ते अस्मायुधायानाददाय दुष्टवे उभाभ्यामुदते नमो बाहुभ्यां नमधन्वने परिदेधन्वनो नीतिरस्मान् प्रणक्तो विश्वरः अथो यविशुदिस्तवारे अस्मन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रिजम्बकाय त्रिपुरान्तकाय त्रिकाक्षिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो हिरण्यवाहवेशे नाम्ये दिशाञ्जवदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां वदये नमो नमस्तस्मिञ्जराय कुशीवदेवतीनां वदये नमो नमो बभ्रुषाय विव्याजनेन्नानां वदये नमो नमो हरिकेशायोपवीजने पुष्टानां वदये नमो नमो भवस्य हेत्ये जगदां वदये नमो नमो रुद्रायादाविने क्षेत्राणां वदये नमो नमः सूरायान्त्यायवनानां वदये नमो नमो रोहिताय स्मवदये वृक्षाणां वदये नमो नमो मन्त्रिणे वारिजाय रक्षाणां वदये नमो नमो भुवन्तये वारिवस्तुराय औषधीनां वदये नमो नमः वृक्षैर्घोषाय क्रन्दयदेवतीनां वदये नमो नमः कृत्स्नबीजाय भावरेत्मनां वदये नमः ॐ नमः सहमानाय याजनां याजनीनां वदये नमो नमः खगुभाय निषङ्गिने स्तेनानां वदये नमो नमो निषङ्गिनेष्वधिपदेतस्कराणां वदये नमो नमो वञ्चरे परिवञ्चरे स्थायूनां वदये नमो नमो निषेदवे परिशरायारण्यानां वदये नमो नमः सृगाभिभ्यो दिघाकुं तद्भ्यो मुष्टदां वदये नमो नमो सिमभ्यो नक्तं जलद्भिज प्रकृन्तानां वदये नमो नमः मुष्णीशिनी गिरिशराय कुलुञ्जानां वदये नमो नमः ईशमभ्यो धनुभावेभ्यश्च वो नमो नमः आधनुभावेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च वो नमो नमः स्मवद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः स्तवाभ्यस्तभावरिभ्यश्च वो नमो नमो अश्वेभ्योऽष्टमरिभ्यश्च वो नमः ॐ नमः यादनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगनाभ्यस्त्रिगुं हरिभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षवरिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातवरिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो माभ्यः शुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो
क्षत्रेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यस्तेनादिभ्यश्च वो नमो नमः क्षत्रभ्यस्सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यिष्टेभ्यो निधारेभ्यश्च वो नमो नमः ईशकृभ्यो नन्दकृभ्यश्च वो नमो नमो मृगयुभ्यश्च वो नमो नमः श्राभ्यश्च वो नमः ओम नमो भवाय च रुद्राय च नमः शर्वाय च वरुदेय नमो नीलक ओम नमः याजनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः गणाभ्यस्पृगम् अतिभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सवरेभ्यश्च वो नमो नमो व्रातेभ्यो व्रातवरेभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महभ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथवरेभ्यश्च वो नमो नमः सेनाभ्यस्तेनादिभ्यश्च वो नमो नमः क्षत्रभ्यस्सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यिष्टेभ्यो निधारेभ्यश्च वो नमो नमः ईशकृभ्यो दन्तकृभ्यश्च वो नमो नमो मृगयुभ्यश्च वो नमो नमः श्राभ्यश्च वो नमः ओम नमो भवाय च रुद्राय च नमः शर्वाय च वशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रवर्तिने गव्यप्रकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय च शिबिरिष्टाय च नमो नीलुष्टमादये शुभने च नमो ह्रस्वाय च वामनाय च नमो बृहते वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आसवेक्षाजिलाय च नमः शीघ्र्याय च शीघ्राय च नमः पूर्व्याय च नमः स्मर्याय च नमः स्रोरस्याय च दीप्याय च ओम नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च विकल्पाय च नमो निगन्याय च बुद्ध्याय च नमः स्तोभ्याय च प्रदर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च कल्याय च नमः श्लोक्याय च भाम्याय च नमो मन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च ओम नमः आशुषेनाय चाशुरथाय च नमः शूराय च विन्धने च नमो वर्विने च वरोधिने च नमो बिल्विने च कवचने च नमः श्रुताय च श्रसेनाय च ओम नमो दुन्दुभ्याय च अनन्याय च नमो दृष्टवे च प्रभुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च दिवदे च नमस्ते क्षेषवेदायुधने च नमः सायुधाय च सुदन्वने च नमः स्तुत्याय च वत्स्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च ओम नमः कोट्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च तप्याय च नमो वात्स्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च ओम हरों हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवचराय च ओम नमस्तेभ्याय च गोल्याय च नमः वार्याय च नमः प्रधरणाय चोत्तराय च नमः आचार्याय च लाभ्याय च नमः शिष्याय च देह्याय च नमस्ते गत्याय च प्रवाक्याय च ओम नमः हिरण्याय च प्रवत्स्याय च नमः हिगुंशिलाय च क्षयनाय च नमः प्रवर्धने च वदस्तये च नमो गोष्ठ्याय च कृत्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च अवरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पावं सत्याय च रस्याय च नमः शिष्याय च हरित्याय च नमो रोप्याय च रप्याय च ओम नमः पूर्व्याय च सोऽव्याय च नमः पर्ण्याय च वर्णनद्याय च नमो पगुरमाणाय च विघ्नते च नमः आक्षिते च प्रक्षिते च नमो वक्तिरेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्मकेभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ओम द्रावे अन्धस्वदे दृढन्नीलोकिता येषां पुरुषाणाम् येषां परोधां मा वेदमा रोमो येषां किञ्चनामवदो याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी ददानो जीवते इमाकं रुद्राय तपसे कवर्धिने क्षयत्रीराय प्रवरामहे मतिं यथा नश्यमसद्विपदे विश्वदे विश्वं पुष्टं ग्रामे अस्मिन्नादनं गणानो रुद्रोतनो मयि स्तुति क्षयत्रीराय नमसा विधेमदे यच्छञ्जयोष्टमनुराय जय विराजनस्यामरवरुद्रप्रणीतो मानो महान्तवरमानोर्भगं मानक्षन्तवरमानोक्षिरं मानो वदे पितरमोदमात्रं प्रजामानस्तनुवो रुद्रजीरिषः मानस्तोके जनये मानमायुषमा
श्रीशुरीशः वीरात्मानोत्प्रभामिदोपधेन विष्णुं दोरमसाविधेमते आरात्ते गोग्नपदपूर्जघ्ने क्षयद्वीराय सुन्दमस्मेतेऽस्तु रक्षाय नोरजदेव प्रोक्षणाय नश्यवयच्छद्विवर्वाः त्वयि श्रुतङ्गप्रसरय्यवाणं मृगन्नभीयमुपहत्तमुग्रं मृडादिरन्त्रेवध्वस्तवानो अनयन्ते अस्त्रिगुणन्धुधीनाः परिणो रुद्रस्य हेतुर्वृणत्वपरिप्रेषस्य दुर्मदीर्घायो अवस्थिरामघभद्रस्तमश्वमेघस्तोगायतनया निर्णया दीर्घुष्टमशिवतमशिवो न सुमना भव अरवे वृक्षायुधं निधाय वृत्तिं वदानहाजलविनागं जग्प्रदागै दिगिरिजविलोहि नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोजमस्मन्निर्बन्धुराः सहस्राणि सहस्रधा बहवोऽस्वरहेदयः तासामीशानो भगवः पराजीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्याम् येषाकं सहस्रयोजने बृहन्मादरपदे अस्मिन् महत्यरहते अन्तरिक्षे भवादि नीलग्रीवाश्रिकण्ठाः शर्वाधः क्षमाधराः नीलग्रीवाश्रिकण्ठादिकं रुद्रावश्रिताः ये वृक्षेषु षस्मिञ्जरा नीलग्रीवाविलोहिताः ये भूतानामधिपतयोभिशिखासः प्रवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु दिवदोजनानो ये पसाम्पतिरक्षजैरहृदायुधा ये तीर्थारित्वजनं सृगामन्दोनिषङ्गिनः य एतावन्तष्टभूयागुं षष्ठदिशो रुद्राविरस्थिरे तेषागुं सहस्रयोजने बृहन्मादन्वति नमो रुद्रेभ्यो ये पृथिव्यां शरिक्षे ये दिविजेषामन्नं वातो वर्षविषवस्तेभ्यो दशप्रातीर्थदक्षिणा दशप्रदेशेभ्यो कीर्तिर्भ्योद्वास्तेभ्यो नमस्ते नो प्रयन्तदेयं विष्णो यष्टनो ते शिरम्भो यं ते दधामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिवबन्धनान् मृत्योर्वक्षे मातनादो यो रुद्रो अग्नो यो अक्षय औषधीषु यो रुद्रो विश्वाभुवना तस्मै रुद्राय नमोऽस्तु ये ते सहस्रमैलं मासामृत्यो मध्याह्नहन्तवे तां यज्ञस्य मायया सर्वानयजामहे मृत्यवे स्वाहा रागाराङ्गिरन्धरुद्रोगामिषान्तकः एनान्येनात्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो अग्ना विष्णुर्धयोर्देवावत्सन्दवाङ्गिरः युम्नैर्वादे विरागनं वाजस्तमे प्रथवस्तमे प्रजदिष्टमे प्रजदिष्टमे दीदिष्टमे कृतष्टमे कृतष्टमे द्रोगष्टमे श्रावष्टमे कृष्टमे ज्योतिष्टमे सुष्टमे कानष्टमे पानष्टमे ध्यानष्टमे दुष्टमे यस्तञ्चमहाधीतञ्चमे वाक्षमे मनष्टमे चक्षुष्टमे श्रोत्रञ्चमे चक्षुष्टमे वरञ्चमहोजष्टमे सहस्रमहादिष्टमे जरातम आत्माटमे तनूष्टमे शर्वटमे वर्वटमे इन्द्राटमे स्थारितमे परोगंहितमे शरीराटमे ॐ ईष्ट्यञ्चमहाधिपत्यञ्चमे मन्यष्टमे भावष्टमे वष्टमे महष्टमे देवाटमे महिमाटमे वरिमाटमे प्रतिमाटमे वृष्ण्याटमे द्रागुयाटमे वृद्धञ्चमे वृद्धिष्टमे सत्यञ्चमे श्रद्धाटमे जगच्चा मेघरञ्चमे वटष्टमे त्रिविष्टमे क्रीडाटमे मोदष्टमे जातञ्चमे जनिष्यमानञ्चमे सूक्तञ्चमे सुभगञ्चमे सिद्धञ्चमे वेद्यञ्चमे भूतञ्चमे भविष्यञ्चमे सुगञ्चमे सुपदञ्चमे रद्धञ्चमे रद्धिष्टमे भक्तञ्चमे कृत्तिष्टमे वदिष्टमे सुमदिष्टमे ॐ शञ्चमे विजष्टमे प्रजञ्चमे रुकामष्टमे कामष्टमे सोमनसष्टमे भद्रञ्चमे श्रेयष्टमे वस्यष्टमे यशष्टमे भगष्टमे द्रवञ्चमे इन्दाटमे दत्ताटमे क्षेमष्टमे दुदिष्टमे विश्वञ्चमे महष्टमे संविष्टमे ज्ञापञ्चमे सोष्टमे प्रसोष्टमे सीरञ्चमे रजष्टमवदञ्चमे वदञ्चमे यक्ष्मञ्चमे रामयच्चमे देवादुष्टमे दीर्घायुष्मञ्चमे रविन्द्रञ्चमे वयञ्चमे सुगञ्चमे भेरञ्चमे सूषाटमे सुदरञ्चमे ॐ ऊर्ध्वमे सोन्द्रताटमे वजष्टमे रजष्टमे घृतञ्चमे मधुरमे सग्धिष्टमे समेधिष्टमे वृजिष्टमे वृष्टिष्टमे दीर्घञ्चमोग्धित्यञ्चमे रजिष्टमे राजिष्टमे पुष्टञ्चमे पुष्टिष्टमे विभुजमे प्रभुजमे बहुजमे भोजष्टमे पूर्णञ्चमे पूर्वरञ्चमे क्षिष्टमे भोजमाष्टमे विञ्चमे क्षिष्टमे गृहयष्टमे जवाष्टमे वाचाष्टमे जनाष्टमे बुद्धाष्टमे खल्वाष्टमे गोधूमाष्टमे वसनाष्टमे प्रियङ्गवष्टमे नवष्टमे श्यामाकाष्टमे नीवाराष्टमे अष्टमाष्टमे वृत्तिकाष्टमे गणेष्टमे वरवदाष्टमे सिकराष्टमे वरस्परयष्टमे हिरण्यञ्जमे अष्टमे सीधञ्चमे प्रवष्टमे श्यामञ्चमे रोहञ्चमे अग्निष्टम आवष्टमे वीरुधष्टम औषधयष्टमे कृष्णवत्स्यञ्चमे कृष्णवत्स्यञ्चमे राम्याष्टमे पशवारण्याष्टयज्ञेन कल्पन्ताम् वित्तञ्चमे वित्तिष्टमे भूतञ्चमे भूतिष्टमे वसुजमे वसुष्टमे कर्मजमे विक्तिष्टमे धष्टमे हेम
हेमष्टमे दिष्टमे कनिष्टमे अग्निष्टमे इंद्रष्टमे सोमष्टमे इंद्रष्टमे सविरागमे इंद्रष्टमे सरस्वतीमे इंद्रष्टमे भूषागमे इंद्रष्टमे बृहस्पतिष्टमे इंद्रष्टमे मित्रष्टमे इंद्रष्टमे वरुणष्टमे इंद्रष्टमे त्वष्टाष्टमे इंद्रष्टमे धाराष्टमे इंद्रष्टमे विष्णुष्टमे इंद्रष्टमे शिरोजमे इंद्रष्टमे वरुणष्टमे इंद्रष्टमे विश्वेजमे देवा इंद्रष्टमे पृथ्वीतमे इंद्रष्टमे अंतरिक्षंतमे इंद्रष्टमे यौष्टमे इंद्रष्टमे दिशष्टमे इंद्रष्टमे मूर्धातमे इंद्रष्टमे प्रजापतिष्टमे इंद्रष्टमे ओम अगुंष्टमे रश्मिष्टमे नाभ्यष्टमे जलदिष्टम उपागुंष्टमे अंतर्यामष्टम ऐन्द्रवायवष्टमे मैत्रावरणष्टम आश्वष्टमे प्रस्थानष्टमे शुक्रष्टमे मन्थेजव आग्रजनष्टमे वैश्वदेवष्टमे ध्रुवष्टमे वैश्वानरष्टमे ग्रहाष्टमे ग्राह्याष्टमे इंद्राग्निष्टमे वैश्वदेवष्टमे वद्वदेयाष्टममाहेन्द्रष्टम आदित्यष्टमे सावित्रष्टमे सारस्वतष्टमे पौष्णष्टमे पाग्ने वरष्टमे नागयोजनष्टमे इदमष्टमे वरिष्ठमे वेदिष्टमे निष्णियाष्टमे त्रिदष्टमे दवराष्टमे ग्रावानष्टमे सर्वष्टमे परमाष्टमे ऋषभरेतमे द्रोणगहष्टमे वायव्यान्तमे भूतवृक्षमहाधवनीयष्टम आग्नेयीर्घञ्चमे वृद्धाञ्चमे गृहाष्टमे सरष्टमे पुरोडाशाष्टमे पटकाष्टमे मृदष्टमे सगाकारष्टमे ओम अग्निष्टमे कर्मष्टमे अष्टमे सूर्यष्टमे प्राणष्टमे शमेनष्टमे पृथ्वीष्टमे दिष्टमे दिष्टमे द्यौष्टमे त्वयन्वयो दिष्टमे यज्ञेन कल्पं दावृक्षमे सावरमे स्तोमष्टमे यष्टमे दीक्षाटमे तवष्टमदष्टमे मदन्तमे होरात्रयोरुष्या बृहद्गदन्धयजमे यज्ञेन कल्पेताम् ओम गर्भाष्टमे वत्साष्टमे त्रयोष्टमे त्रयवीतमे नित्यवाष्टमे नित्योहीतमे पञ्चाष्टमे पञ्चावीतमे त्रिवत्सष्टमे त्रिवत्साष्टमे दुर्यवाष्टमे दुर्योहीतमे अष्टवाष्टमे अष्टौहीतम उक्षाष्टमे वशाष्टमे वेष्टमे अध्वाष्टमे धेनुष्टम आयुर्यज्ञेन कल्पताम् आनो यज्ञेन कल्पताम् आनो यज्ञेन कल्पताम् ज्ञानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् ओम एकादशमे विश्वष्टमे पञ्चदशमे सप्तदशमे नवदशमे एकादशदशमे त्रयोदशदशमे पञ्चदशदशमे सप्तदशदशमे नवदशदशमे एकविंशतिष्टमे त्रयोविंशतिष्टमे पञ्चविंशतिष्टमे सप्तविंशतिष्टमे नवविंशतिष्टमे एकत्रिंशतिष्टमे त्रयस्त्रिंशतिष्टमे चतुष्टमे षोडशमे द्वादशमे षोडशमे विंशतिष्टमे चतुर्विंशतिष्टमे अष्टाविंशतिष्टमे द्वात्रिंशतिष्टमे षट्त्रिंशतिष्टमे चत्वारिंशतिष्टमे चतुश्चत्वारिंशतिष्टमे अष्टाचत्वारिंशतिष्टमे द्वादशप्रसवश्च द्विदशकृतश्च यस्यां थौ वनस्पतिश्चादिपतिश्च ओम इडादेव घोरमणयज्ञनेरुहस्मदर्थावराजगं श्रीजगद्विश्वे देवास्तोत्रमादः पृथिवाधर्मामायगं सेत् मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवदेन देवेभ्यो वाचमुद्यातं शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवावन्त शोभाये विदुरोरवदन्तु ओम शान्ति शान्तिः ओम तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगानुपेतजं छन्नो अस्तु द्विपदे छञ्चतुष्पदे ॐ शान्तिः ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपालो सर्वोऽपि विश्वनो भूत्वाम् अत्यरिष्ठदशाकुलं पुरुषदेवेदकं सर्वं यद्भूतं यद्भव्यम् उदामदत्तस्येषाणः इदन्नेनाजरोहरि एतावानस्य महिमा अरोध्यायागश्चपूरुषः पादोऽस्य विष्णाभूतानि दिवारस्यामृतं दिवि दिवारोर्भवरैपुरुषः पादोऽस्येहाभवात्मनः तदो विश्वं यक्रामरो साशरासनेति तस्माद्विराजो विराजो परिपूरुषः प्रजालोक्यरिष्यता पश्चाद्भूमिर्धोपरः यत्पुरुषेण हविषा देवा यज्ञमटन्ददां वसन्तोऽस्यासीराज्यं ग्रीष्मयुद्धशरद्धरिः सप्तास्यासङ्करजयः त्रिसप्तसमिदः प्रजाः देवाय यज्ञं धन्वानाः अवद्धं पुरुषं पशुं नैयज्ञं वरे विप्रोक्षन्नो पुरुषं जातवक्रतः तेन देवाय यन्ता आख्यादुयष्टये तस्मात् यज्ञात् सर्वभूतः संवृतं प्रजराज्यम् अशोकस्तागतक्रेवायं यानो आरण्यां ग्राम्याश्रये तस्मात् यज्ञात् सर्वभूतः रजस्तामादिगिरे शुन्दाकं देगिरे तस्मादो यजस्तस्मादजायता तस्मादश्वाजायन्ता एकेनो भजातरः तावो हरिगिरे तस्मादो तस्माज्जाता अजावयः यत्पुरुषं यदधो तदधाज्यकल्पयन्नो गृहन्यवस्य गौबाहु तागुरुवाराच्येते ब्राह्मणोऽस्ति
ऊर्ध्ववासीयो बाहुराजन्यः पुरः पूर्वोदरस्तयद्वैश्यः अध्यावं दोत्रो अजायता चन्द्रमा प्रदो जातः चक्षुः सूर्यो जायता मुखानन्द्रश्चाग्निश्च प्राणाग्नायुर्जायता नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्योगसमवर्तता अभ्यां गोवर्धश्रोत्रादो तथा लोकापुम् अकल्पयन्नो वेदाः वेदं पुरुषं महान्तम् आदित्यवर्णं नमस्तु बाले सर्वान् लोकान् विजयति धीरः नामानि कृत्वा विरञ्जितास्ते धारापरस्ताख्यमुदाजहार शक्रः प्रविद्वान् सहस्रः तमेवं विद्वान् अमृतैः भवति नान्यः पन्थाय नाय विद्यते यज्ञेन यज्ञमे यज्ञदेवाः तानि धर्मान् यासन्नो तेनागं महिमान् सृजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यस्सम्भूरः पृथिव्येरसाच्च विश्वकर्मणस्तमवर्तनादि तस्य त्वष्टा विदधद्योगवेदे तत्पुरुषस्य विष्णुवाचानोक्ते वेदाहमेनं पुरुषं महान्तम् आदित्यवर्णं नमस्कारस्तारो तमेवं विद्वान् उक्तहेवदे नान्यः पन्था विद्यते जनाय प्रजापतिश्च विगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः प्रजान्तयोनिम् इतीनां परिवीक्षन्ति तेजसः यो देवेभ्यः यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रजाय ब्राह्मणे ऋतं ब्राह्मं यजयन्तः देवाग्रजप्रवन् यस्त्रैवं ब्राह्मणो विद्यालो तस्य देवासनपतेः ह्रीष्टते लक्ष्मीष्टपत्योः अहोरात्रे पार्श्वे नक्षत्रानुरूपम् अष्टिरोव्यात्मम् इष्टं मनिषाण अमं मनिषाण सर्वं मनिषाण तच्छंयोरावणीमहे भागं यज्ञाय भागं यज्ञमुदये दैवी स्वस्तिरस्तुरः स्वस्तिर्वादिशेभ्यः ऊर्ध्वन्तिकादिभेषजं शन्नो अस्मद्विपदेः शञ्चुदुष्पदे ओम शांति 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 ओम हिरण्यवर्णां हरणीं सुवर्णपदस्वयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमुमाः तां महाभाजातवेदो लक्ष्मीवर्गामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अष्टपूर्वां प्रथमभ्याम् अस्तिनाः प्रबोधिनीं श्रियं देवीं वक्त्रये श्रीर्मा देवी जतां सांसोऽस्तिनां हिरण्यप्राकारां मात्रानुवन्दीं दुष्टां प्रपयन्तीं अदवेत्रामत्मनां तामिव वक्त्रये श्रियं चन्द्रां प्रभासां यजसाचरन्तीं श्रियं लोके देवजुष्टावधानां तामग्निमीश्वरमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां ताम्रणे आदित्यवर्णे तपसो जयातो वनस्पतिस्तववृक्षोधविल्वः तस्य फलादितपसावन्तमायान्तरायाष्टवाक्या अलक्ष्मीः उपैदुमां देवजगत्कीर्तिष्टमरणाथः प्रादुर्भूतोस्तराष्टे शृङ्गेतिवृन्दरात्मे श्रुतिवासामरां ज्येष्ठलक्ष्मीर्नादयाम्यहम् अभोदिमतप्रत्यञ्च सर्वान्यन्नरमेकहालो गन्धद्वारां सुराधर्जां शिवष्टान्तरीश्रीं ईश्वरेकं सर्वभूतानां तामियो भक्तये श्रियं श्रीर्मे भजलो अलक्ष्मीर्मे नश्यलो मनतः कामवाटोलिं वाचस्पत्यमधीमहि अशोरागं रोपन्नस्य मे श्रीराम दिशः कर्तवेन प्रजां भूतामयसम्भवकर्तमा श्रियं वादजले कुले वादनं पद्मानीम् आपस्पजन्तसिद्धादिक्वेकवदनेकरे निजदेवीं मातरं श्रियं वादजले कुले आत्मां पुष्करणीं पुष्टिं सुवर्णां हिंवणीं गौर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावः आत्मां यःकरणीं जिष्टिं तिङ्गलां पद्मानीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमावः तां महाभाजातवेदो लक्ष्मीमृगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योष्मान् विन्देयं पुरुषानहम् महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् ओम यादवेरसे सर्वामसोपमनादे यतोनिजः निवेदः सदा पारुजरज दुर्गा विश्वानामे विसन्धुन्दरदात्यग्निः तामग्निगणां तवसाकन्दे वैरोदरिं गर्भवते विशिष्टां दुर्गां देवीं शरणमहं प्रपद्ये सदरसरसे नमः अग्नेत्वं पारयामद्यो अस्मान् स्वस्ति दुर्गा विश्वाः ओष्टपृथ्वी भवावती भवादोकाय जनयाजनयोः विश्वानो दुर्गाः जातवेरस्मिन् सनापादरदारमनुषि अग्ने अग्निमन्मनसाकणानो अस्माकं बोध्यविदातनूनां रुद्राजकं सहमानमुद्रमक्तिकं भवेम परमार्थस्थानो सनः पारुषगज दुर्गा विश्वाक्षामद्देवो अदुरितात्यग्निः रत्नोषगमीड्यो अध्वरेषु धनाच्चहो दानव्यष्टदत्सि स्वाञ्चाग्ने धर्मं विद्वयस्वास्मभ्यञ्जसो भगवानयस्व गोविरजुष्टमहिषिष्टं समेन्द्रविष्णोऽनुसरेम नाकस्य वृष्णमभिसंवदानो वैष्णवीं लोकैवानयन्तां कात्यायनाय विद्महे कन्यकुमारीमहि तन्नो दुर्गे प्रचोदयात् ओम यस्ते मन्यो विहद्वजसाय सहवोजः पुष्यति विश्वमानयो साज्ञावरासमाजन्वया आयुजातः सुदेवः दातासुरा मन्युन्द्रो मन्युदेवासदेव मन्युरो दावरणो जातवेदाः मन्यं विषकील देवानधीर्या पाहिनो मन्योदवसाभजोधाः अभिः मन्योदवहस्तैः यां तपसा युजामिजहि शत्रोनो अमित्रः वक्त्रः न स्युहाजविष्टाव सौम्याभरात्मन्नः तमेवं योजास्वयं
यजन्ते स्मे कृपाङ्कुरीशीनस्तवरे विश्वराय अनयो वज्रण्यभिमामावत्सः वरस्यो नृवोऽध्यापे अभिप्रेः रक्षिततोपवामेधा रुद्राजङ्घना बहूदि योऽपि देधरुणं मध्वो अग्रमुभाववांशप्रथमादुराव पयामन्यो सरथवादं दोहर्षमानासोऽभिषरावत्मः दिग्मेशवायुधा संशिनः नाविप्रजं ददरो अग्निरूपाः अग्निर्मन्यो जलसहस्रेनानिरस्तवरे भूतयेधि अस्मयशब्दोऽग्निवयस्तवेदो जगनानवगतोदस्सा सहस्रमयोभिमानिवस्मे रुजन्रणन्त्ररणन्त्रे हिषत्रो उग्रं देवायो नन्मारुद्धे वशीवसन्मयसे यत्वम् एकोपघोरापसंयमे विद्वाविषं विषं युधये संशिनाधि अकृतरक्तया युजावयन्तिवन्तं घोषं विरजाय गृह्महे विजेषकृन्द्रादिकाणवप्रभोस्माकं मनियो अधिपापमेह प्रियन्ते नाम सहरे गणेमसिरित्माकं संजला बबोधा आहूत्या सहजापत्रसायकसहो विभर्ष्य विहोदोत्तरं रत्नानो मन्यो सह मेध्ये ग्रहाधरस्य वरहो संसृजे संसृष्टं धर्मभयं समाक्रमस्मभ्यं दत्तामरणष्टमनियो ध्येयं सदा नाभवे हिषत्रवःपरादिनाथो अभरणयन्तां धन्वरागाधन्वराजिश्रेयं धन्वरादेवराः समरोर्जेम नमश्शत्रोर्कटामन्नो धर्मनासर्वाः प्रतिशोर्जेम आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत्प्रचोदयात् ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षिवर्यजत्राः श्रीरङ्गैः स्तुष्टवापुंसस्तनूभिः यजेम देवहि नञ्जनायो तस्य न इन्द्रो वृद्धश्रवाः तस्य नः कोशा विश्ववेदाः तस्य नस्तार्क्ष्योरिष्टनेमिः तस्य नो बृहस्पतिर्दधातु ॐ शान्तिः ॐ शन्नो विक्रमः वरुणः शन्नो वरुणः शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि वेदं वदिष्यामि सत्यं वदिष्यामि तन्मामवदो तद्वक्तारमवदो अवतु माम् अवतु वक्तारम् ॐ शान्तिः ॐ नमो ब्रह्मणे नमो स्पग्नये नमः पृथिव्यै नमो ओषधीभ्यः नमो वाजे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः ॐ आभिर्गेर्भ्यनिरतो नमो नमाज्ञाये हरिवो वर्धमानः यदा स्तोत्रक्षमहि गोत्रा प्रजासभोजिष्टभाजो अजरे स्याम ब्रह्मप्रावानिष्पदं लोपाहासीत् ॐ शान्तिः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः हर नमः पार्वतीपतये हर हर महादेव भोलाशंकर भगवान की उमामहेश्वर भगवान की जय। श्री उमामहेश्वर स्वामिने नमः वामदेवाय नमः स्नानं समर्पयामि। वामदेवाय नमः स्नानं समर्पयामि। ज्येष्ठाय नमः वस्त्रं समर्पयामि। ज्येष्ठाय नमः वस्त्रं समर्पयामि। श्रेष्ठाय नमः वगीतं समर्पयामि। रुद्राय नमः भस्मविलेपनं समर्पयामि। रुद्राय नमः श्री उमामहेश्वर स्वामिने नमः भस्मविलेपनं समर्पयामि। कालाय नमः गन्धं समर्पयामि। श्री उमामहेश्वर स्वामिने नमः कालाय नमः गन्धं समर्पयामि। कलविकरणाय नमः बिल्वदलां समर्पयामि। ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारं एकविल्वविश्वार्पणं त्रिशाखैर्विभद्रैश्चाचित्रैः कोमलैः शुभैः तव पूजां करिष्यामि। एकविल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागेमानवन्दृष्ट्वा एकविल्वं शिवार्पणं दन्त्यष्टकोटिदानानि अष्टमेधिशनानि च कोटिकन्यामहादानम् एकविल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकविल्वं शिवार्पणम् अज्ञानेन कृतं पापं ज्ञानेनाभिरुपञ्चेतो तत्सर्वं नाशभयातो एकविल्वं शिवार्पणम्। श्री उमामहेश्वर स्वामिने नमः।
श्री उमामहेश्वर स्वामिने नमः बिल्वदलान् समर्पयामि ओम निधनपदये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः जलाय नमः जललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गद्वस्थावयति वायुमन्यं पवित्रं श्री तिरु उमामहेश्वर स्वामिने नमः तिलाक्षरान् समर्पयामि नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदये अम्बिकापदय उमापदये पशुपदये नमो नमः श्री उमामहेश्वर स्वामिने नमः रुद्राक्षमालिकां समर्पयामि ओम शिवाय नमः ओम महेश्वराय नमः ओम शंभवे नमः ओम पिनाकिने नमः ओम शशिशेखराय नमः ओम विरूपाक्षाय नमः ओम कवर्धने नमः ओम नीललोहिताय नमः ओम शंकराय नमः ओम शूलपाणिने नमः ओम खड्वांगिने नमः ओम शिवविष्टाय नमः ओम अंबिकानाथाय नमः ओम श्रीकंठाय नमः ओम भक्तवत्सलाय नमः ओम भवाय नमः ओम शर्वाय नमः ओम त्रिलोकेशाय नमः ओम श्रीकंठाय नमः ओम शिवाप्रियाय नमः ओम उग्राय नमः ओम कपालने नमः ओम कामारये नमः ओम अंधकासुरसूदनाय नमः ओम गंगाधराय नमः ओम दलाटाक्षाय नमः ओम कालकालाय नमः ओम कृपानिधये नमः ओम धीमाय नमः ओम परशुहस्ताय नमः ओम मृगपालिने नमः ओम जटाधराय नमः ओम कैलासवासने नमः ओम कवचने नमः ओम कठोराय नमः ओम त्रिपुरान्तकाय नमः ओम वृषाङ्काय नमः ओम वृषभारूढाय नमः ओम भस्मोद्धूर्जविग्रहाय नमः ओम सामप्रियाय नमः ओम त्रयीमूर्तये नमः ओम अनीश्वराय नमः ओम त्रिकालज्ञानसम्पन्नाय नमः ओम भुवनेश्वराय नमः ओम परमेश्वराय नमः ओम तारकाय नमः ओम भवाय देवाय नमः ओम शर्वाय देवाय नमः ओम ईशानाय देवाय नमः ओम पशुपतये देवाय नमः ओम रुद्राय देवाय नमः ओम उग्राय देवाय नमः ओम भीमाय देवाय नमः ओम महादेव देवाय नमः ओम भवस्य देवस्य पत्न्ये नमः ओम शर्वस्य देवस्य पत्न्ये नमः ओम ईशानस्य देवस्य पत्न्ये नमः ओम पशुपतये देवस्य पत्न्ये नमः ओम रुद्रस्य देवस्य पत्न्ये नमः ओम उग्रस्य देवस्य पत्न्ये नमः ओम भीमस्य देवस्य पत्न्ये नमः ओम महादेव देवस्य पत्न्ये नमः श्री उमामहेश्वर स्वामिने नमः नानाविधः परिमलपत्र पुष्पाणि समर्पयामि बलाय नमः श्री उमामहेश्वर स्वामिने नमः धूपमाघ्रापयामि बलाय नमः श्री उमामहेश्वर स्वामिने नमः श्री उमामहेश्वर स्वामिने नमः बलाय नमः धूपमाघ्रापयामि बलप्रभुजनाय नमः श्री उमामहेश्वर स्वामिने नमः दीपं दर्शयामि सर्वभूतनमाय नमः नैवेद्यं गायत्र्याभिः प्रोक्ष्य गायत्र्याभिः प्रोक्ष्य गायत्र्याभिः प्रोक्ष्य श्री उमामहेश्वर स्वामिने नमः बीजापूरफल कदलीफल निवेदनं समर्पयामि श्री उमामहेश्वर स्वामिने नमः ओम प्राणाय स्वाहा उदानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि शुद्ध आचमनीयं समर्पयामि मनोन्मयः ताम्बूलार्थे अक्षतान् समर्पयामि मङ्गलनीराजनम् ओम अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु सर्वभूतेभ्यः श्री उमामहेश्वर स्वामिने नमः कर्पूरनीराजनं दर्शयामि नीराजनानन्तरम् आचमनीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर महादेव ओम सद्यो जातं प्रपद्या सद्यो जाताय वै नमो नमः भवे भवेनाय भवे भवस्समां भवोद्धवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमद
पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मा ब्रह्मा शिवो मे अस्तुतरा शिवो न कर्मणा न प्रजया धनेन त्यागे दैगे वृत्तमानशो परेण नागन्निः गङ्गुहायां विद्धाजले विद्यलयो विहन्ति वेदान्तविज्ञानदर्शिरार्थास्सन्न्यासयोगाद्यरयश्रद्धदत्ताः ते ब्रह्मयोगेर्परान्तकाले परामृतान्तरिमुच्यन्ति सर्वे दक्रं निभावं तममेश्वभूतं यत्पुण्डरेकं परमभ्यदग्रस्थं तत्राविरक्रं गगनं विशोकस्तस्मिन्नन्तस्तलवादरव्यं यो वेदारोस्मरः प्रोक्तो वेदान्ते यः प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्तमहेश्वरः शिवमाहेश्वरस्वामिनः सुवर्णदिव्यमन्त्रपुष्पाणि समर्पयामि आत्मप्रदक्षिणनमस्कारां समर्पयामि यस्य स्तुत्याय नामो जपः यूनं सम्पूर्णायां सद्यो वन्दिनं चिरं मन्त्रहीनं व्याहीनं भक्तिहीनं परमेश्वर यत्पूजितं मया देव परिपूर्णं तमस्तुते अनेन लघुन्यासपूर्वक लघुन्यासपूर्वक रुद्रवादाभिषेकेन भगवान् सर्वात्मकासनं श्री उमामहेश्वरस्वामिने विघ्नावृन्दार्पणमस्तु श्री परमेश्वर भगवान की जय। हर नमः पार्वती पतये हर हर महादेव। श्री जगदम्बा महारानी की जय। हर नमः पार्वती पतये हर हर महादेव। ह्रां नमः शिवाय ह्रीं नमः शिवाय यावया मृत्या अमृगं यवयस्ते नमोऽर्म्ये अधानस्तुतरा भव सत्यास्सन्तु यजमानस्य कामाः। हर नमः पार्वती पतये हर हर महादेव। ఇది కూనూరు ఉమామహేశ్వర దేవాలయము స్ఫటిక శివలింగ బాణము ప్రత్యేకంగా కాశీ నుంచి తెప్పించడం జరిగింది. చాలా మహిమాన్వితమైనటువంటిది. అందరూ కూడా నమస్కారం చేసుకోండి. శుభం. ఓం నమః శివాయ.